भुवस्वस्तदुस्तारा सविता प्रणवामः यज्ञो यज्ञपतिर्यज्वा यज्ञो यज्ञवाहनः यज्ञभृत्यज्ञभृत्यग्ने यज्ञभृत्यज्ञसाधनः यज्ञान्तकृत्यन्नमन्नमन्नादयेव च अयमयोनि स्वयञ्जातो वैखानः सामगायनः देवकी नन्दनः स्रष्टा क्षितीशा पापनाशनः शङ्खवृन्नन्दकी चक्री शासधर्माधरः राजाकपाणि रक्षोभ्य सर्वप्रहरणायः शङ्खवृन्नन्दकी चक्री शासधर्माधरः राजाकपाणि रक्षोभ्य सर्वप्रहरणायः श्री सर्वप्रहरणाय ओम नमः इति वनमाली गतिशांति शक्ति चक्री चनन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवो विरक्षतु वनमाली गतिशांति शक्ति चक्री चनन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवो विरक्षतु वनमाली गतिशांति शक्ति चक्री चनन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवो विरक्षतु श्री